शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। गुरवे सर्वलोकानां भिषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। जन्माद्यस्य यदोऽन्वयातितरदच्चार्तेष्वभिघ्नस्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यं दियत्सूरयः। तेजो वारिमृदां यदा विनिमयो यत्र त्रिसर्गो मृषा दाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि। धर्मप्रोञ्चितकैतवोऽत्र परमो निर्मत्सराणां सदां वेद्यं वासवमत्र वस्तु शिवदं तापत्रयोन्मूलनम्। श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्य तत्र कृतिभिः शुश्रूषुभिस्तक्षणात्। निगमकल्पतरोर्गलितं फलं शुकमुखादमृतद्रवसंयुधं पिबत भागवतं रसमालयं मुहुरघोरसिका भुवि भावुकाः। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरहकातर आजुहाव पुत्रेदि तन्मयतया तरवोऽभिनेदु तं सर्वभूतहृदयं मुनिमानदोऽस्मि। यस्वानुभावमखिलश्रुतिसारमेघम् अध्यात्मदीपमतितितीर्षदां तमोन्दं संसारिणां करुणयाः पुराणगुह्यं तं व्याससूनुमुपयामि गुरुमुनीनां। मूगं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवं। यं ब्रह्मा वरुणेन्द्ररुद्रमरुद स्तुन्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैः गायन्ति यं सामगाः। ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुःसुरासुरगणा देवाय तस्मै नमः। कोमलं कूजयन् वेणुं श्यामलोऽयं कुमारगः वेदवेद्यं परं ब्रह्म वासदां पुरतो मम। भूतैर्महद्भिर्य इमा पुरो विभुः निर्माय चेदे यदमूषु पूरुषः भुङ्क्ते गुणान् षोडश षोडशात्मकः सोऽलङ्कृशिष्ट भगवान् भजांसि मे। सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तावत्रय विनाशाय श्रीकृष्णाय वयं नुमः। श्रीहरे नमः श्रीहरे नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। अद एकविंशतितमोऽध्यायः। विदुर उवाच स्वायम्भुवस्य च मनोर्वंशः परमसम्मदः कद्यतां भगवन् यत्र मैथुनेनैधिरे प्रजाकां प्रियव्रतोत्थानपादौ सुधौ स्वायम्भुवस्य वै यदा धर्मं जुगुप्पदु सप्तद्वीपवतीं महीं तस्य वै दुहिता ब्रह्मन् देवहूतीति विश्रुता पत्नी प्रजापतेरुक्ता कर्दमस्य त्वया नख तस्यां स वै महायोगी युक्तायां योगलक्षणैः ससर्ज कथिता वीर्यं तन्मे शुश्रूषवे वद। रुचिर्यो भगवान् ब्रह्मन् दक्षो वा ब्रह्मणः सुतः यदा ससर्ज भूतानि लब्ध्वा भार्यां च मानवीं मैत्रेय उवाच प्रजासृजेति भगवान् कर्दमो ब्रह्मणोदितः सरस्वत्यां तपस्तेपे सहस्राणां तत्समाश्रदश ततः समाधियुक्तेन क्रियायोगेन कर्दमः सम्प्रपेदे हरिं भक्त्या प्रपन्नवरदाशुषम् तावत् प्रसन्नो भगवान् पुष्कराक्षकृते युगे दर्शयामास तं शक्त शाब्दं ब्रह्म तदद्वुभुः सदं विरजमर्काभं सिदः पद्मेत्मात्मफलस्वजं स्निग्धनीलालगव्राद वक्त्राब्जं विरजोऽम्बरं किरीटिनं कुण्डलिनं शङ्खचक्रगदाधरं श्वेतोत्पलक्रीडनगं मनःस्पर्शस्मितेक्षणं विन्यस्तचरणाम्भोज मंसदेशे गुरुत्मदः दृष्ट्वा केवस्थितं वक्षः श्रियं कौस्तुभकन्दरं जातहर्षोपदन्मूर्ध्ना क्षितौ लब्धमनोरथः गीर्भिस्त्वभ्यगृणात् प्रीति स्वभावात्मा कृताञ्जलिः ऋषिरुवाच जुष्टं वदाद्याखिल सत्वराशे सांसिध्यमक्ष्णोत्स्तव दर्शनानः यदर्शनं जन्म विरीड्य सद्भिः राशासशास्ते योगिनो रूढयोगाः
ये मायया ते हदमेधसत्त्वत् पादारविन्दं भव सिन्धुपोदम् उपासते कामलवाय तेषां राशीशं श्यामा निरयेऽपि ये स्युः तदा च साकं परिवोढुकामकां समानशीलां गृहमेदधेनुम् उभेयिवान्मूलमशेषमूलं दुराशयः कामदुकां कृपस्य प्रजापतेस्ते वचसाधीशतन्द्या लोकः किलायं कामकदोऽनुबद्धः अहं च लोकानुगतो वहामि बलिं च शुक्ला निमिषाय तुभ्यम् लोकांश्च लोकानुगतान् पशूश्च हित्वा श्रितास्ते चरणातपत्रम् तपरस्परं तद्गुणवादसीदु पीयूष निर्यापितदेहधर्माः न ते जराक्षभ्रमियारुरेषां त्रयोदशाशं त्रिदशं षट्पि पर्व षण्येमनन्दति यत्तृणाभिः कराळस्तोत्रो जगदाचिद्यदावत् एकस्वयं सञ्जगदश्रिसक्षया द्वितीययात्मन्निधियोगमायया सृजस्य दप्पासि पुनर्ग्रसिष्यसे यदोर्ननाभिर्भगवन् स्वशक्तिभिः नैतद्बदाधीश पदं तवेप्सितं यन्मायया नस्तनुषे भूतसूक्ष्मम् अनुग्रहायास्त्वभिहर्हि मायया लसत्तुलस्या विलक्षितः तं त्वानुभूत्यो परदक्रियार्थं स्वमायया वर्तितलोकतन्त्रं नमाम्यभीष्मं नमदीयपादः सरोजमल्पीयसि कामवर्षं ऋषिरुवाच इत्यव्यलीगं प्रणुदोऽब्जनाभस्तमाबभषे वजमसामृतेन सुपर्णपक्षो वीरोजमानः प्रेमस्मितोद्वीक्षण विभ्रमद्भ्रूः श्रीभगवानुवाच विदित्वा तव चैत्यं मे पुरैव समयोजितद् यदर्थमात्मन्नियमैस्त्व ऐवेकं समर्चितः न वै जातुमुषै स्यात् प्रजाध्यक्षमदर्हणं भवद्विद्येष्विदतरां मयि सङ्गृभिदात्मनां प्रजापतिः सुतः सम्रान् ननुर्विख्यातमङ्गलः ब्रह्मावर्तं यो दिवसन् शास्ति सप्तार्णवं माहिम् स चैकविप्रराजर्षिर्महिष्याशदरूपया आयास्यति दिदृक्षुस्त्वां परश्वाधर्मकोविदः आत्मजामसितापाङ्गीं वयःशीलगुणान्वितां मृगयन्तीं पदिं दास्यन्त्यनुरूपायते प्रभो समाहितं ते हृदयं यत्रेमान् परिवत्सरान् सा त्वां ब्रह्मन् नृपवधुः काममाशु भजिष्यति यात आत्मभृतं वीर्यं नभदा प्रसविष्यति वीर्ये त्वदीये ऋषय आधास्यन्त्यञ्जसा स्मनः त्वं च सम्यगनुष्ठाय निदेशं म उषत्तमः मयि तीर्थीकृताशेष क्रियार्थो मां प्रपश्यते कृत्वा दयां च जीवेषु दत्त्वा चाभयमात्मवान् मय्यात्मानं सहजग्ध क्षण्यस्यात्मनि चापि मां सहाहं स्वाशलकलया त्वद्वीर्येण महामुने तव क्षेत्रे तव हि देवह्यूत्यां प्रणेशे तत्त्वसंहितां मैत्रेय उवाच एवं तमनुभाष्याध भगवान् प्रत्यगक्षजक जगाम बिन्दुः सरस्वत्या परिश्रितात् निरीक्षतस्तस्य ययावशेषः सिद्धेश्वराभिष्टुदसिद्धमार्गः आकर्णयन् पत्ररथे प्रदक्षै उच्चारितं स्तोममुदूर्णसाम अध सम्प्रस्थिते शुक्ले कर्दमो भगवान् ऋषिः आस्ते स्वबिन्दुसरसि तं कालं प्रतिपालयन् मनुस्यन्दनमास्थाय शादकौम्बपरिच्छदम् आरोप्य स्वां दुहितरं सभार्य पर्यडन् महीं तस्मिन् सुधन्वन्वह्यनि भगवान् यत् समादिशत् उपायादाश्रमपदं मुनेशान्तव्रतस्य तद् यस्मिन् भगवतो नेत्रा न्यप्यत्तन्नश्रुबिन्दवः कृपया सम्बरे तस्य प्रपन्नेऽर्पितया भृशं तद्वै बिन्दुस्सरो नाम सरस्वत्या परिप्लुतं पुण्यं शिवान्मृतज्जलं महर्षि गणसेवितं पुण्यद्रुमलताजालैः कूजत् पुण्यमृगद्विजैः सर्वतु फलपुष्पाढ्यं वनराजिश्रियान्वितं मत्तद्विजगणैर्कुष्टं मत्तभ्रमरविभ्रमं मत्तबर्हिडालोपम् आह्वयन् मत्तकोकिलं कदम्बचम्बकाशोक करञ्जबकुलासनैः कुन्दमन्दारकुडजैः चूदपोतैरलङ्कृतं कारन्दैव
प्लवैर्हंसैः कुरर्रैर्जलकुक्कुडैः सारसैश्चक्रवाकैश्च चकोरैर्वल्गूकूजितं तदैव हरिणैः क्रोडैः श्वाविद्गवयकुञ्जरैः गोपुच्छैर्हरिभिर्मकैर्नकुलैर्नाभिविवृतं प्रविश्य ततीर्थं वर आदिराजस्नहात्मजः ददर्श मुनिमासीनं तस्मिन् गुदहुदाशनं विद्योतमानं वपुषा तपस्युग्रयुजाचिरं नाधिक्षामं भगवतः स्निग्धापाङ्गावलोकनात् तद्व्याहृदात्मृतं कला पीयूषश्रवणेन च प्रांशून् पद्मफलासाक्षं जडिलं चीरवाससम् उपसंश्रित्य मलिनं यदार्कणमसंस्कृतम् अधोडजभुमायादं नृदेवं प्रणदं पुरः सपर्यया पर्यगृह्णात् प्रतिनन्द्यानुरूपया गृहीतार्हणमासीनं संयदं प्रीणयन् मुनिः स्मरन् भगवदादेशम् ऐतिह्याश्लक्ष्णया गिरां न्यूनं चङ्क्रमणं देव सदां संरक्षणाय ते वदाय च सदां यस्त्वं हरे शक्तिर्हि पालिनी योर्केन्द्वन्द्रीण वायूनां यमधर्मप्रचेतसां रूपाणि स्थान आदस्ते तस्मै शुक्लाय ते नमः नयदारदमास्थाय जैत्रं मणिगणार्पितं स्फुरर्जगचण्डको दण्डो रथेन त्रासयन्नखान् स्वस्यै चरणसुक्षुण्णं वेपयन्मण्डलं भुवः विकर्षन् बृहतीं सेनां पर्यडस्यंशुमानिव तदैव सेदवः सर्वे वर्णाश्रमनिबन्धनाः भगवद्रक्षिता राजन् भिद्येरन् वदस्युभिः अधर्मश्च समेदेद लोलुपैर्व्युङ्ग्यशैर्नृभिः शयाने त्वयि लोकोऽयं दस्युग्रस्तो विनक्ष्यति अदाभिपृच्छे त्वां वीर यदर्थं त्वमिहागतः तद्वयं निर्व्यलीकेन प्रतिपद्यामहे हृदाम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे एकविंशतितमोऽध्यायः। श्रीहरे नमः श्रीहरे नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द।